परमङ्गुहायति यत्र विश्वं भवत्येकरूपम् इदं कृष्णेरतुभज्यायो मानाः सर्विदो अव्यानोषधभ्राः प्रतत्वोचेदमृतस्य विद्वान् गन्धर्वो धाम परमङ्गुहायत् त्रीणि पदानि निहिता गुहास्य यस्तानि वेद स पितुष्पिता सदा स नः पिता जोनिता स उत बन्धुर्धामानि वेद भुवनानि विश्वा यो देवानान्नामध एका एव तं सम्प्रश्नं भुवनायन्ति सर्वा परिद्यावा पृथिवी सद्य आयमुपातिष्ठे प्रथमजामृतस्य वाचामिव वक्तरि भुवनेष्ठादास्युरेशनन्वेषो अग्निः परिविश्वा भुवनान्यायामृतस्य दन्तं विधातं दृशेकम् यत्र देवा अमृतमानशानाः सोमा